अथ श्री गणेश नामाष्टक स्तोत्रम्। प्रिय मित्रों नमस्कार। जो भी व्यक्ति भगवान श्री गणेश के नामों के अर्थ वाले इस स्तोत्र का तीनों संध्याओं पाठ करता है वह सुखी रहता है और उसे सभी कार्यों में विजय मिलती है। उसके पास से विघ्न उसी तरह भाग जाते हैं जैसे गरुड़ के पास से सर्प। भगवान गणेश की कृपा से वह ज्ञानी हो जाता है। पुत्र की इच्छा रखने वाले को पुत्र, पत्नी की कामना रखने वाले को उत्तम पत्नी की प्राप्ति होती है। मूर्ख व्यक्ति भी विद्वान और श्रेष्ठ कवि बन जाता है। अतः हम सभी को तीनों संध्याओं में श्री गणेश नामाष्टक स्तोत्र का पाठ या श्रवण अवश्य ही करना चाहिए। तो चलिए हम स्तोत्र का पाठ आरंभ करते हैं। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यर्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर्य वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यर्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर्य वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च। यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर् वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम्। विष्णुदन्तैश्च नैवेद्य यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर्य वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनते यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्मां एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम्। विष्णुदन्तैश्च नैवेद्य यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर्य वन्दे लम्बोदरं च तं शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनते यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः। बलं प्रधानं सर्वास्मां एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यर् यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर्य वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनते यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवं। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्मां एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यर् यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर्य वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धिन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातोय मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनते यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवं। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद् ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर् वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातो मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनते यथोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर् वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातो मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नः पलायन्ते वैनतेयाद्यथोरगः गणेश्वर प्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर् वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं गजवक्त्रं नमाम्यहम्। गुहस्याग्रे च जातो मा विभूर्तो हरालये वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नः पलायन्ते वैनतेयाद्यथोरगः गणेश्वर प्रसादेन महाज्ञानी भवेद्ध्रुवम्। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। ज्ञानार्थवाचको गश्च रश्च निर्वाणवाचकः तयोरिसं परमं ब्रह्म गणेशं प्रणमाम्यहम्। एकशब्दः प्रधानार्थो दन्तश्च बलवाचकः बलं प्रधानं सर्वास्माम् एकदन्तं नमाम्यहम्। दीनार्थवाचको हेश्च रम्बः पालकवाचकः दीनानां परिपालकं हेरम्बं प्रणमाम्यहम्। विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकं। विष्णुदन्तैश्च नैवेद्यस्य लम्बोदरं पुरा पित्रा दैत्यश्च विविधैर् वन्दे लम्बोदरं च तं। शूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम्। विष्णुप्रसादपुष्पं च यन्मूर्धन्मुनिदत्तकं तद्गजेन्द्रवक्त्रं युक्तं। गजवक्त्रं नमाम्यहं। गुहस्याग्रे च जातोय मा विभूर्तो हरालये। वन्दे गृहाग्रजं देवं सर्वदेवाग्रपूजितम्। एतं नामाष्टकं दुर्गे नामभिः संयुतं परं। पुत्रस्य पश्य देवे च तदा कोपं तथा कुरु। एतनामाष्टकं स्तोत्रं नानार्थसंयुतं शुभं। त्रिसन्ध्यं यः पठेन्नित्यं स सुखी सर्वतो जयी। ततो विघ्नाः पलायन्ते वैनतेयाद्यथोरगाः। गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवं। पुत्रार्थी लभते पुत्रं यथार्थी विपुलां स्त्रियं। महाजङ्गकवीन्द्रश्च विद्यावांश्च भवेद्ध्रुवम्। इति श्री गणेशनामाष्टक स्तोत्रं सम्पूर्णम्।